श्री सिद्धिविनायकाय नमः। अथ श्री विनायकाष्टकम्। एकदन्तमीशपुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकायकान्तिशोभितं वराननम् काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नदाववह्निवारिवारिवारिवाहकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभुजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम्। अथ श्री हनुमत् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं
जितेन्द्रियादिवन्दितं नमामि रामपालितम् महासमुद्रलङ्घितं महोरगादिनाशितम् प्रपञ्चभारहारकं नमामि विघ्नघातकम् सुधामयूखधारकं विरोधिवर्गदारकम् कृपाकटाक्षगोचरं नमामि भक्तनागरम् अथ शनिभार्या एवं शनिस्तोत्रम् यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीशपुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तराय नायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननम् काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकम् सावधानताकरं सरस्वतीप्रदायकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकम् विघ्नमेघजालनाशकारि चण्डमारुतम् विघ्नदाववह्निवारिवारिवारिवाहकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं
विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितम् शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुम् देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितम् सर्पखेटभुजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकं विशेषकर्मकारकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदं भक्तविघ्ननाशकम् ये पठन्ति सादरं समस्तसिद्धिदं स्तवम् ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम् अथ श्री हनुमत् अष्टकम् विलोभनीयशेखरं महाप्रतापि वानरम् त्रिलोकभक्तरञ्जनं भजे समीरनन्दनम् जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकम् विभीषणादिमण्डितं नमामि राममण्डितम् कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनम् पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम् महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम् सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम् अथ शनिभार्या एवं शनिस्तोत्रम् यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत्
तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीश पुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्त सूर्यमन्तराय नायकम्। अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननम्। काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम्। नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकम्। सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं विघ्नमेघजालनाशकारि चण्डमारुतम् विघ्नदाववह्निवारिवारिवारिवाहकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभुजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकम् ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम्। अथ श्री हनुमत् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितम् कपीशयोगकारकं नखायुधारिघातकं
निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम् अथ शनिभार्या एवं शनिस्तोत्र यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीशपुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तराय नायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकम् सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं
विघ्नमेघजालनाशकारि चण्डमारुतम् विघ्नदाववहनि वारि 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 वाहकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितम् विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितम् शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुम् देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितम् सर्पखेटभुजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकं विशेषकर्मकारकम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदं भक्तविघ्ननाशकम् ये पठन्ति सादरं समस्तसिद्धिदं स्तवम् ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम् अथ श्री हनुमत् अष्टकम् विलोभनीयशेखरं महाप्रतापि वानरम् त्रिलोकभक्तरञ्जनं भजे समीरनन्दनम् जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकम् विभीषणादिमण्डितं नमामि राममण्डितम् कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनम् पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम् महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम् सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम् अथ शनिभार्या एवं शनिस्तोत्रम् यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः
शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीश पुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्त सूर्यमन्तरायनायकम्। अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं। काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम्। नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकम्। सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नदाववह्निवारिवारिवारिवाहकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभुजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्। श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकम्। ये पठन्ति सादरं समस्तसिद्धिदं स्तवम् ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम्। अथ श्री हनुमत् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं। जगज्जनार्चितार्चितं जगज्जनानुमोदितं
पुरारिनाम जापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितम् कपीसयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनम् पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम् महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम् सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम् अथ शनिभार्या एवं शनिस्तोत्रम् यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीशपुत्रमाखुवाहमीश्वरं विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम्
सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नदाववह्निवारिवारिवारिवाहकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभुजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम्। अथ श्री हनुमत् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम् यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम् महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ शनिभार्या एवं शनिस्तोत्र। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय
कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु। एकदन्तमीश पुत्रमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्त सूर्यमन्तराय नायकम् अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननम् काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानताकरं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नमत्तनागसिंहमुग्रनेत्रनाशिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नदाववह्निवारिवारिवारिवाहकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नसिन्धुवाडवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभुजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं
ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति सम्। अथ श्री हनुमत् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरम् त्रिलोकभक्तरञ्जनं भजे समीरनन्दनम्। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम्। विखण्डितं त्रिपातकं समीरणात्मजातकम् विभीषणादिमण्डितं नमामि राममण्डितम्। कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम्। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनम्। पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम्। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम्। सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ शनिभार्या एवं शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। श्री गणपति हनुमत् शनिदेवार्पणमस्तु।